प्रिय दर्शकों नमस्कार। कर्मपथ में आपका बहुत बहुत स्वागत। आज के वीडियो के माध्यम से हम सभी प्रकार के छोटे बड़े पूजन पाठ अनुष्ठान आदि में बोले जाने वाले स्वस्ति वाचन मंत्र एवं मांगलिक श्लोकों का वाचन करेंगे, जिसके द्वारा आप कर्मकांड सीख सकते हैं। पूजन क्रम में शुद्धासन में पूर्वाभिमुख बैठ जाएं। संपूर्ण पूजन की सामग्री अपने सम्मुख रख लें। यजमान के हाथ में गंधाक्षत पुष्प दें और अपने हाथ में लेकर स्वस्ति वाचन का पाठ आरंभ करें। हरि ओम मा आनो भद्राः क्रतवो जन्तु विश्वतो दब्धासो अपरीतास उद्भिदः देवानो यथा सदमिद्वृधे असन्नप्रायुवो रक्षितारो दिवे दिवे देवानां भद्रा सुमतिर्यजुयतां देवानां गुंरातिरभिनो निवर्ततां मां देवानां सख्यमुपसेदिमा वयं देवान आयुः प्रतिरन्तु जीवसे तान् पूर्वयानि विदाहुमहे वयं भगं मित्रमदितिं दक्षमस्त्रिधं मां अर्जमणं वरुणगुं सोममश्विना सरस्वती नः शुभगामयस्करत तन्नो वातो मयो भुवातु भेखजं तन्माता पृथिवी तत्पिता द्यौः तद्ग्रावाणः सोमसुतो मयो भुवस्तदश्विना शृणुतं धिष्ण्याजुवं मा तमीशानं जगतस्थस्थुखस्पतिं धियं जिन्वमवसेहुमहे वयं मा पूखानो यथा वेदसामसद्वृधे रक्षिता पायुरदब्धः स्वस्तये स्वस्ति न इन्द्रो वृद्धस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारक्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु पृखदस्वा मरुतः पृश्निमातरः शुभं यावानो विदथे खुजग्मयः अग्निजिह्वा मानवः सूरचक्षसो विश्वेनो देवा अवसागमन्निह भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्जजतराः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिर्व्यासेमहि देवाहितं जदायुः शतमिन्नु शरदो अन्ति देवा जतरा नश्चकरा जरसन्तनूनां पुतरासो जतरा पितरो भवन्ति मानो मध्यारीरिखतायुर्गन्तोः अदितिर्द्यौरदितिरन्तरिक्षमदितिर्माता स पिता स पुत्रः विश्वे देवा अदितिः पञ्चजना अदितिर्जातमदितिर्जनित्वं द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः श्यामा शान्तिरेधि यतो यतः शमीहसे ततो नो अभयं कुरु। सन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः सुशांतिः सर्वारिष्टशांतिर्भवतु। हाथ में लिए हुए गंधाक्षत पुष्प भगवान को समर्पित कर दें। दाहिने हाथ में अक्षत लेकर भगवान को नमस्कार करते हुए एक एक नाम से भगवान के चरणों में अक्षत छोड़ते जाएं। ओम श्री लक्ष्मी नारायणाभ्यां नमः। ओम उमामहेश्वराभ्यां नमः। ओम वाणी हिरण्यगर्भाभ्यां नमः। ओम सचीपुरंदराभ्यां नमः। ओम मातापितृचरणकमलेभ्यो नमः। ओम इष्टदेवताभ्यो नमः। ओम ग्रामदेवताभ्यो नमः। ओम वास्तुदेवताभ्यो नमः। ओम कुलदेवताभ्यो नमः। ओम स्थानदेवताभ्यो नमः। ओम एतत्कर्मप्रधानदेवताभ्यो नमः। ओम गुरुचरणकमलेभ्यो नमः। ओम सर्वेभ्यो देवेभ्यो नमः। ओम सर्वेभ्यो ब्राह्मणेभ्यो नमः। ओम भूर्भुवः स्वः श्री सिद्धिबुद्धिसहिताय ओम महागणाधिपतये नमः। बचे हुए अक्षत भगवान के चरणों में समर्पित कर दें। हाथ जोड़कर मंगल श्लोकों का वाचन करें। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटो विघ्ननाशो विनायकः धूम्रकेतुर्गणाध्यक्षो भालचन्द्रो गजाननः द्वादशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा संग्रामे संकटे चैव विघ्नस्तस्य न जायते। शुक्लाम्बरधरं देवं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अभीप्सितार्थसिद्ध्यर्थं पूजितो यः सुरासुरैः सर्वविघ्नहरस्तस्मै गणाधिपतये नमः। सर्वमङ्गलमङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। सर्वदा सर्वकार्येषु नास्ति तेषाममङ्गलं येषां हृदिस्थो भगवान् मङ्गलायतनं हरिः। तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपते तेऽङ्घ्रियुगं स्मरामि। लाभस्तेषां जयस्तेषां कुतस्तेषां पराजयः येषामिन्दीवरश्यामो हृदयस्थो जनार्दनः। यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिर्ध्रुवा नीतिर्मतिर्मम। अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। स्मृते सकलकल्याणभाजनं यत्र जायते पुरुषं तमुजं नित्यं व्रजामि शरणं हरिं। सर्वेष्वारम्भकार्येषु त्रयस्त्रिभुवनेश्वराः देवादिशन्तु नः सिद्धिं ब्रह्मेशान जनार्दनः। विश्वेशं माधवं ढुण्डि दण्डपाणिं च भैरवं वन्दे काशीं गुहां गङ्गां भवानीं मणिकर्णिकां। वक्रतुण्डमहाकाय कोटिसूर्यसमप्रभ अविघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। श्रीमन्महागणाधिपतये नमः। प्रिय दर्शकों, इस प्रकार से प्रत्येक पूजन कर्म में आप स्वस्ति वाचन, देव आवाहन एवं मांगलिक श्लोकों का पाठ सीखें। यदि अभी तक आपने हमारे चैनल को सब्सक्राइब नहीं किया तो कर लें, शेयर कर दें, लाइक भी करें, जिससे हमारा उत्साहवर्धन होगा। मिलते हैं एक और अगले वीडियो के साथ। ओम नमः शिवाय।